पुरुषोत्तमाय नमः। ॐ अधोक्षाय नमः। ॐ नागचन्द्राय नमः। ॐ अच्युताय नमः। ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रियै नमः। ॐ अमृतोद्भवाय नमः। ॐ कमलाय नमः। ॐ चन्द्रसौरभ्यै नमः। ॐ विष्णुपत्न्यै नमः। ॐ वैष्णव्यै नमः। ॐ वरारोहाय नमः। ॐ हरिवल्लभाय नमः। ॐ दारिण्यै नमः। ॐ देवदेविकायै नमः। ॐ लोकसुन्दर्यै नमः। ॐ महालक्ष्मी नमः। ॐ श्रीदेव्यै नमः। ॐ भोजव्यै नमः। ॐ नीलादिव्यै नमः। ॐ गोदादिव्यै नमः। ॐ श्रीरङ्गनायकै महालक्ष्मी नमः। ॐ अस्मद्गुरुभ्यो नमः। ॐ अस्मद्गुरुभ्यो नमः। ॐ अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीपराङ्कुशदासाय नमः। श्रीमद्यामनमनये नमः। श्रीराममित्राय नमः। श्रीपुण्डरीकाक्षाय नमः। श्रीमन्नाथमनये नमः। श्रीमते श्रीगोपाय नमः। श्रीमते विद्युत्सेनाय नमः। श्रियै नमः। श्रीधराय नमः। समस्तपरिवारविशिष्टाय सर्वदिव्यमङ्गलविग्रहाय श्रीमते नारायणाय नमः। नृत्यवाद्यादिगीतादि पुराणपठनादि राजोपचारे सकले सन्तुष्टो भव राघव, सन्तुष्टो भव माधव, सन्तुष्टा भव माधवे। वैकुण्ठे तु परे लोके श्रिया साकं सन्मते आस्ते विष्णुरतिज्ञां मा भक्ते भागवते सह सा कामादिरवस्तोरि। पीताम्बरधरस्रग्वे साक्षान् मन्मथमन्मथ साक्षान् मन्मथमन्मथ। जयतु जयतु देवो देवकी नन्दनोऽयं, जयतु जयतु विष्णो विष्णुवंशप्रदीप, जयतु जयतु मेघ श्यामल कोमलाङ्गो, जयतु जयतु पृथिवी वारणासो मुकुन्दः। मङ्गलाशासनपरे स्मदाचार्य पुरोगमे सर्वस्य पूर्वैराचार्यै सत्कृतायास्तु मङ्गलम्, सत्कृतायास्तु मङ्गलम्। ॐ भगवन्नारायण विमतानुरूपस्वरूपरूपगुणविभवैश्वर्यशील ध्यनवधिकातिशयातिसङ्ख्येय कल्याणगुणगणां पद्मनालयां भगवतीं श्रियं देवीं नित्यानवाहिनीं निरवद्यां देवदेवदिव्यमैषीम् अखिलजगन्मातरम् अस्मन्मातरम् असरण्यशरण्य अनन्यशरण शरणमहं प्रपद्ये त्वत्पादारविन्दैगल शरणमहं प्रपद्ये।